विलंबिवेणी भुजगोत्तमाङ्गस्फुरन्मणिभ्रान्तिमुपानयन्तम् स्वरोचिषोल्लासितकेशपाशम् महेशी चूडामणिमर्पयामि त्वामाश्रयद्भिः कबरीतमिश्रैः बन्दीकृतं द्रागिव भानुबिम्बम् मृडानि चूडामणिमादधानम् वन्दामहे तावकमुत्तमाङ्गम् स्वमध्यनद्धहाटकस्फुरन्मणिप्रभाकुलं विलम्बिमौक्तिकच्छटा विराजितं समन्ततः निबद्धलक्षचक्षुषा भवेन भूरिभावितम् समर्पयामि भास्वरं भवानिफालभूषणम् मीनाम्भोरुहखञ्जरीटसुषमा विस्तारविस्मारके कुर्वाणे किल कामवैरिमनसः कन्दर्पबाणप्रभाम् माध्वीपानमदारुणेति चपले दीर्घे दृगम्भोरुहे देविस्वर्णशलाकयोर्जितमिदम् दिव्याञ्जनन्दीयताम् मध्यस्थारुणरत्नकान्तिरुचिरां मुक्तामुखोद्भासिताम् दैवाद्भार्गवजीवमध्यगरवेर्लक्ष्मीमधः कुर्वतीम् उत्सिक्ताधरबिम्बकान्तिविसरैः भौमीभवन्मौक्तिकां मद्दत्तामुररीकुरुष्व गिरिजेनासा विभूषामि माम् उडुकृतपरिवेशस्पर्धया शीतभानोः इव विरचितदेहद्वन्द्वमादित्यबिम्बम् अरुणमणिसमुद्यत्प्रान्तविभ्राजिमुक्तम् श्रवसि परिनिधेहि स्वर्णताटङ्कयुग्मम् मरकतवरपद्मरागहीरोत्थितगुलिकात्रितयावनद्धमध्यम् विततविमलमौक्तिकञ्च कण्ठाभरणमिदं गिरिजे समर्पयामि नानादेशसमुत्थितैर्मणिगणप्रोद्यत्प्रभामण्डलव्याप्तैराभरणैर्विराजितगलां मुक्ताच्छटालङ्कृतां मध्यस्थारुणरत्नकान्तिरुचिरां प्रान्तस्थमुक्ताफलव्राताम्बचतुष्किकां परशिवे वक्षस्थले स्थापय अन्योन्यं प्लावयन्ति सततपरिचलत्कान्तिकल्लोलजालैः कुर्वाणामज्जदन्तः करणविमलतां शोभितेव त्रिवेणी मुक्ताभिः पद्मरागैः मरकतमणिभिर्निर्मिता दीप्यमानैः नित्यं हारत्रयीते परशिवरसिके चेतसि द्योततान्नः करसरसि जनाले विस्फुरत्कान्तिजाले विलसदमलशोभे चञ्चदीशाक्षिलोभे विविधमणिमयूखोद्भासितं देवि दुर्गे कनककटकयुग्मं बाहुयुग्मे निधेहि।